अम्मा अपागो रेतागो सजनिवति गुरुवा स्वाहा भौमाग्राय नमः अयवृता वृत्तप्रदाय नमः। ओम मधुदासाग्ने प्रतीजा गृहीत्वा मिष्टा पुरुषे ससंसुते धावयं च अस्मिन् जगति अदुतरस्मिन् विश्वे देवादिवादि गतमर्दनेषु जलीदय जवदयितं प्रजासु तदस्मासु प्रवीणं देहि ब्रह्म बृहस्पतिमाग्राय नमः कैलवृत्तप्रदाय नमः। ध्यायमारुतिरगत्रम्बया सुमन्द्रजापतिः ऋतेन सत्यमिन्द्रिया विपानको सुक्रमं दश इन्द्रसेन्द्रिय मिदं वयमृतं मधुर्वा स्वाहा शुक्रमहाग्राय नमः। तैलवदा मम देवीरविष्टया आपो भवन्तु प्रीतैः संयोरमे द्रवन्तु नः शनिश्चरमाग्राय नमः। तैलवदा वृत्तपदाय नमः। ध्याय ध्यानम् ॐ कण्डात् कण्डात् परोवन्ति परुगाः परुगस्वरी एवानुरूपी प्रदनुसहस्रेण सतेन च राहुमाग्राय नमः। तैलवदा वृत्तपदाय नमः। ॐ केतुं गृणवर्णगीतवेपे सुमर्यापि शशि संसुरवीरजायता गुरुवस्वाहा केतुमाग्राय नमः। गुरुवस्वाहा नमग्रसैतेन तैलवदा वृत्तपदाय नमः। नमः राधासं नमः दाक्यं नमः हरिं स्वाहा गन्धो नमः पुष्पाणि उदराः धूपस्वाहा दीपस्वाहा धूपदीपार्चमल्यार्चयाचुण्यं कृताः नैवेद्याः वृक्षं वृक्षं देव तारञ्जनं देवमुद्रा महामुद्रा वृद्ध्यासु दीपकर्तिता हस्ते जलकं महाराजाय समयच्छन्दिदेवयामि नमः। प्राणाय स्वाहा ज्ञानाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा प्रार्थनापूर्वकं नमस्करोमि नमः नमः। जवाकुसुमसङ्काशां कश्यपेया महाधृति तं द्वारि सर्वपापाग्नं प्रणतस्मै दिवाकर नमो सावित्रे जागात् प्रसूति हृदिनाशयितवि त्रायिमयाय त्रिगुणात्मधारिणे वीराञ्जिनाय।